श्रीभगवानुवाच इमौ विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत् एवं परं पराप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप योगो नष्टः परन्तप स एवयं मया तिद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतु जन्म परं जन्म विवस्वतः कथमेतद्विजानीयन् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन जन्मानि तव चार्जुन तन्यहौ वेद सर्वाणि न त्ववेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम् इवैयो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामिति चोर्जुन। वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो जनत्पासा पूता मद्भावमागताः यथा यथा मां प्रपद्यन्ते तंस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धि यजन्ता इह देवतः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चातुर्वर्ण्यं मया सृष्टं गुणाकर्मभिर्भागशः तस्य कर्तारमपि मां विद्याकर्तारमभ्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मय्योभिजति इति मायोभिजानाति कर्मभिर्न च बध्यते कर्मभिर्न स बध्यते।
एवं जात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम्। किं कर्म किमाकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्जात्वा मोक्ष्यसे शुभात्। कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्यत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत्। यस्य सर्वे समारम्भः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पान्दितं बुद्धः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्ता सर्वपरिग्रहः शरीरां केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यत्रोच्छालभसन्तुष्टो द्वन्द्वातीतो विमात्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानवस्थितचेतसः ज्ञानयासरतः कर्म समग्रं प्राभिलीयते ब्रह्मार्पणं ब्रह्माहविर्ब्रह्मग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञै योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञेनैवोपजुह्वति श्रोत्रादीनिन्द्रियान् यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयान्यन्या इन्द्रियाग्निषु जुह्वति।
सर्वानिन्द्रियकर्माणि प्राणकर्माणि प्राणकर्मणि चापरे आत्मसंयम योगाग्नौ जुह्वतिज्ञानदीपिते द्रव्ययाज्यस्तपो यज्ञा योगयज्ञस्तथा परे स्वाध्यायज्ञनयज्ञश्च यतयः संसितव्रतः अपने जुह्वति प्राणां प्राणिपानं तथा परे प्राणपानगतिरुत्वा प्राणायामपरायणाः अपरे नियतहाराः प्राणिषु जुह्वति सर्वेभ्येते यज्ञविदो यज्ञक्षपि कल्मषः यज्ञक्षापि कल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनां नायल्लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरुत्सत्तमा एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विधितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यामयाद्याज्यस् ज्ञानयज्ञः परन्तपा सर्वं कर्मखिलं पार्थज् ज्ञाने परिसमाप्यते तद्विद्धि प्राणिपातेन परिप्राश्नेन सेवया उपदेक्ष्यन्ति ते जानन् ज्ञानिनस्तत्त्वदर्शिनः यज्जत्वा न पुनर्मोहम् एवैयास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यास्यात् मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृज्जिनं सन्तरिष्यसि यथैधांसि समिद्धोऽग्निर्भस्मसात् कुरुतेऽर्जुन सर्वकर्माणि भस्मसात् कुरुते तथा
न हि ज्ञानेन सदृशं पवित्रामिह विद्यते तत्स्वाध्याययोगसंसिद्धः कालेनात् मनिबिन्दति श्रद्धावान् लभते जानन् तत्परः संयतन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरे नाधिगच्छति अचिरे नाधिगच्छति. Last two more slokas. Ajyascha shraddha nascha संशयात्मा विनश्यायति नायल्लोकोऽस्ति न परे नायल्लोकोऽस्ति न परो न सुखं संशयात् मनः योगासन्न्यस्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मावन्तन्न कर्माणि निबध्नन्ति धनञ्जय तस्माद्दाज्ञान सम्भूतं हृच्छ्थैञ्ज्ञानसिनात्मनः चिद्वैनं संशयाय योगम् तिष्ठ भारत. ओम तत्सदिति श्रीमद्भागवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः. ओम श्रीकृष्णार्पणमस्तु.